विदेशेषु धनं विद्या व्यसनेषु धनं मतिः परलोके धनं धर्मः शीलं सर्वत्र वै धनम्। धनं धनम् इति किम्? क्रयणशक्तिः एव धनं। धनम् इति लोके प्रसिद्ध्यन्ति। क्रयणशक्तिः इति, किन्तु तदेव धनं न इति एतत् सुभाषितं वदति। यदि धनस्य अर्थः क्रयणशक्तिः इति लोकव्यवहार अनुसारं मन्यते चेत् धनस्य किं प्रयोजनम् इति कोऽपि न प्रश्नं पृच्छति। लोके सर्वे जानन्ति एव जीवनाय धनस्य अतीव आवश्यकम् अस्ति इति। धनम् अस्ति चेत् जनानाम् आदरः भवति। धनेन कोऽपि क्रेतुं शक्यते सुखजीवनाय इति जनाः चिन्तयन्ति, किन्तु तत् असत्यं। तदेव धनस्य प्रयोजनं न। धनं तु धर्मसाधनं। धर्मकार्यसम्पन्ने तद्वारा पुण्यप्राप्त्यर्थे धनस्य अतीव साधकत्वम् अस्ति। अतः एव अस्मिन् सुभाषिते धनवत् अन्यवस्तूनां महत्त्वं प्रदर्शयित्वा सर्वधनानां शीलं प्रधानम् इति विशेषेण उक्तम्। दरिद्राः धनम् अपेक्षन्ते। किमर्थं? धनेन दुःखं दूरीकर्तुम् इच्छन्ति। अतः दरिद्रेभ्यः धन अपेक्षणं भवति। धनसम्पादनाय अतीव क्लिष्टं स्वीकुर्वन्ति दरिद्राः। किन्तु धनेन सर्वत्र सुखं लब्धुं न शक्यते। यत् विद्यया लभ्यते तत् धनेन न सम्भवति। धनेन न सम्भवति। यत् दुःखं मत्या निवार्यते तत् धनेन न भवितुं न अर्हति। मरणानन्तरं जीवाः यं लोकं गच्छन्ति तस्मिन् लोके धनस्य किं प्रयोजनं? धनेन सह केनापि न लोकप्राप्तिः भवति। अन्यलोकप्राप्तिः न भवति। धनेन सह न भवति। मर्त्यलोके इहलोके मर्त्यलोके सम्पादितधनेन स्वर्गलोके वा नरकलोके कोऽपि प्रयोजनं न भवति। तस्मिन् लोके तु धर्मरूपधनं प्रयोजनं। केवलं तल्लोके न अस्मिन् लोके अपि धर्मरूपधनम् आवश्यकम्। यदि स्वदेशात् विदेशं गच्छति चेत् तत्र कस्य उपयोगं भवति? प्रधानतया धनस्य वा ज्ञानस्य वा? ज्ञानस्य एव प्रधानतया उपयोगं भवति। विद्या एव धनवत् भवति। धनेन यत् सम्पादयितुं शक्नोति तत् विद्यया सुलभतया भवति। यत् धनेन न सम्भवति तदपि विद्यया सुलभतया भवति। अतः एव उक्तं विदेशेषु विद्या धनम् इति। व्यसनेषु धनं मतिः। तद्वत् व्यसनेषु दुःखसमये कष्टकाले किं धनं भवति? का धनं भवति? मतिः धनं
भवति। यस्य व्यसनस्य जयं धनेन न भवति तत् मत्या कर्तुं शक्नोति। अतः सुभाषितं वदति व्यसनेषु मतिः धनम् इति। परलोके तु अस्मिन् लोके सम्पादित पुण्यफलम् एव धनं भवति। एवं दृष्टं विदेशेषु विद्या प्रधानं, व्यसनसमये मतिः प्रधानं, परलोके धर्मः इति। अतः एव एतेषां धनसादृश्यत्वं प्रकटयति सुभाषितम्। एतेषां प्रयोजनं तु भिन्नभिन्नस्थाने एव भवति, भिन्नभिन्नस्थाने एव भवति, किन्तु शीलं तु धनमेव। कुत्र? सर्वत्र सदा सर्वस्मिन् काले शीलम् एव धनं भवति। अतः एव आचारस्य श्लाघनं करोति सुभाषितम्। भवन्तः यत्र कुत्रापि भवेयुः, यदि शीलवान् चेत् तदेव भवतां धनम्। शीलवान् पुरुषः सर्वत्र प्रशंस्यते। शीलवत् कोऽपि सदृश वस्तु लोके नास्ति। एतावत् सुभाषितं शीलप्रशंसां करोति। शीलं सर्वत्र वै धनम् इति। विद्या तु विदेशेषु धनं, मतिः तु व्यसनेषु धनं। धनवत् भवति मतिः व्यसनेषु, विद्या विदेशेषु धनवत् भवति, परलोके धर्मः धनवत् भवति, किन्तु शीलं सर्वत्र धनवत् भवति इति सुभाषितं प्रशंसां करोति।